ॐ श्रीगणेशाय नमः। विष्णोर्दिव्यसहस्रनामस्तोत्रम् श्रीवेदव्यास उवाच। ॐ अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यास भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीनारायणो देवता अमृतासूद्भवो भानुरिति बीजम् देवकी नन्दनः तिष्ठेति शक्तिः उद्भवः शोभनो देवः इति परमो मन्त्रः शङ्खबृन्नन्दगी चक्रे कीलकम् सारङ्ग धन्वा गदाधरः इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसाम सामगः सामेति कवचम् आनन्द परं ब्रह्मेति योनिः ऋतुः सुदर्शनः कालः इति दिग्बन्धनम् श्री विश्वरूप इति ध्यानम् श्री महाविष्णुर्प्रीत्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः। ॐ श्री परमात्मने नमः। ॐ यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्याप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः तमेव चार्चयन्नित्यं भक्त्याः पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यश्च यजमानश्च मेव च। ॐ श्रीगणेशाय नमः। विष्णोर्दिव्यसहस्रनामस्तोत्रम्